ओम नमो भगवते वासुदेवाय। ओम श्री गुरुभ्यो नमः। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। पीताम्बरं करविराजित शङ्खचक्रकौमोदगी सरसिजं करुणासमुद्रं राधा सहायमतिसुन्दरमन्दहासं वातालयेश मनिषं हृदि भावयामि। अथ पंचशतमं दशकं वत्सासुरवतवर्णनं बकासुरवतवर्णनं च तरलमधुकृद्वृन्दे वृन्दावनेतमनोहरे पशु सुभिः साकौ वत्सानुपालनलोलुभः फलधर सगोदेव श्रीमन् विच्छेदितधारयन् कवलमुरली वेत्रन् नेत्राभिरामतनुन् तनुत्युदिः विहित जगति रक्षल् लक्ष्मीकराम्बुजलालितं तदति चरणत्वन्त्वौ वृन्दावने त्वयि भावने किमिव न भवौ सम्पत् सम्पूरितन्तरुवल्लरी सलिलधरणी गोत्रक्षेत्रातिकं कमलापते विलसतुलभे कान्तारान्ते समीरन शीतले विपुल यमुना तीरे गोवर्धनाचलमूर्धसु ललित मुरलीनाद सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यौ वत्साकृतिं त्वमुदैक्षताः रभस विलसत्पुच्छौ विच्छायतोऽस्य विलोकयन् किमपि बलितस्कन्धं तन्त्रप्रतीक्षमुतीक्षितम् कमतचरणेऽभिप्रविभ्रामयन् मुहुरुच्छगैः गुहचन महावृक्षे चिक्षेबितक्षतजीवितम् निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणम् निपतन जवक्षुण्णक्षोणीरुषक्षतकानने दिविपरिमिलद्वृन्दा वृन्दारकाकुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धन् ऊर्ध्वं कुतस्कुसुमावली निपतति तवेत्युक्तो भालैः सहेलमुदैरयः झटिति जनुदक्षेपे नोद्वं ततस्तरुमण्डलात् कुसुमनिकरः सोऽयं नूनं समेधि शनैरिति वचन दिवसे भूयो भूयस्तरे परुषातपे तपन तनया पाद पातुं कथा भवता तादयः चलितकृतं प्रेक्षामासुर्बहं खलु विस्मृतं शिदितरकुचेते कैलासशैलमिवापरम् विपदि सलिलं गोपौ राते भवन्तमभित्रुदः सकिल निखिलन्नग्निप्रख्यं पुनर्तृतमुत्मवन् तलयिदु महात्रोट्या कोट्या तथा शुभवान् विभो कलसन पिता चञ्चु प्रकृत्य तदारतं सपदि सकजां सन्दृष्टुवा मृतां खलु पूतनां मनुजमहमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयै याते तस्मिन् प्रति सुमनोगणे कृति सुमनो वृन्दौ वृन्दावनात् गृहमय्यथाः ललित मुरलीनादन् दूरान् निशम्य वधूजनैः वरिदमुपगम्याराधारूढमोदमुदीक्षितः जनित जननी नन्दानन्दः समीरण मन्दिरः
वसते शौरे दूरीकुरुष्व ममामयान् इति श्रीमन्नारायणीये वत्सासुरवधवर्णनम् अकासुरवधवर्णनं चेति 50तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ 51तमं दशकम् अगासुरवधवर्णनम्। कदाचनौ व्रजसुषिभिः समं भवान् वनासने विहितमतिप्रकेतराम् समावृतो बहुधरवत्समण्डलैः सते मनैर्निरगमतीशजेमनैः विनिर्यतस्तव चरणाम्बुजत्वयात् उदञ्चितन् त्रिभुवन पावनं रजः मगर्षय पुलकधरैः कलेबरैः उदूहिरे त्रुद भवति क्षणोत्सवाः प्रचारयन् प्रचारयत्य विरलसात्वले तले पशून् विभो भवति समं कुमारकैः अगासुरोऽन्यरुणदहाय वर्तनीं भयानकः सपदि शयानकाकृतिः महाचलप्रतिमदनोर्गुहानिपः प्रसारितप्रतितमुखस्य कानने मुखोदरं विहरण कौतुकाद्गताः कुमारः किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नकोदरं क्वदत्तनौ पशुपकुले सवात्सके विदन्निदन् त्वमपि विवेशित प्रभो सुगृज्जनौ विशरणमाशु रक्षितुम् गलोदरे विपुलितवर्ष्मणा त्वया महोरहे लुठति निरुद्धमारुते त्रुधं भवान् विदलित कण्डमण्डलः विमोचयन् पशून् विनर्ययौ शनन्ति स्वदुपगमार्थमस्तिदम् महासुरप्रभव महो महत् विनिर्गते त्वयिति निलीनमञ्जसा नभस्थले ननुर्दरथो जगुसुराः सविस्मयैः कमलभवादिभिः सुरैः अनुत्रुतस्तदनुगतः कुमारकैः तिने पुनस्तरुणदशामुपेषि स्वकैर्भवा नतनुत भोजनोत्सवम् विशाणि कामापि मुरलीं निदम्बगे निवेशयन् कबलधरकराम्बुजे प्रकाशयन् कलवचनैः कुमारकान् बुभोचितत्रुतश गणैर्मुदानुतः सुखासनन् त्विह तव कोपमण्डले मगाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिद शवरैर्जगत्पते मरुत्पुरी निलय गतात् प्रपाहि माम् इति श्रीमन्नारायणीये अगासुरवधवर्णनं नाम 51तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ 53तमं दशकम् ब्रह्मकृत वत्सापहारवर्णनम्। अन्यावतारनिके निगरेष्वति निरीक्षितन्ते भूमातिरेकमपि वीक्ष्य तदा गमोक्षे ब्रह्मा परीक्षितुमनास परोक्षभावम् निन्येत वत्सगणान् प्रविदत्य मायां वत्सान वीक्ष्य विवशे पशुपोत्करेतान् आनेत काम इव तातृमतानुवर्ती त्वं स्वामि भुक्त कबलो गतवां तदानीं भुक्तां तिरोदित सरोज भवत्कुमारात् वत्सायितस्तदनुकोपकणायितस्त्वं शिख्यादि पाण्डमुरली कबलातिरूपः प्राक्वत् विकृत्य विपिनेषु चिराय सायं त्वं माययात बहुधा व्रजमाययाथ त्वामेव शिख्य कबलादिमयन्तदानः भूयस्त्वमेव पशुवत् सकबालरूपः
गोरूपिणीभिरविकोपवधूमयीभिः आसादितोऽसि जननी भिरति प्रहर्षात् जीवं हि कञ्चिदभिमानवशात्न स्वकीयं मत्वा तनूज इति रागपरौ वहन्त्यः आत्मानमेव तु भवन्तमवाप्य सूनुं प्रीतिययुर्न कियती वनिताश्च गावः एवं प्रतीक्ष्ण विजृम्भित हर्षभार निःशेष गोपगणलालित भूरिमूर्तिं त्वामग्रजो त्वामग्रजोऽपि बुभुते किल वत्सरान्ते ब्रह्मात्मनोरपि महानिवयोर्विशेषः वर्षावतौ नवपुरातन वत्सपालान् दृष्ट्वा विवेकमजुर्णे गृहिणे विमूढे प्रादीसृश प्रजिनवान् मकुटाङ्गदादि भूषां सदुर्भुजयुज सजलाम्बुधावान् प्रत्येकमेव कमला परिलालिताङ्गान् गोहीन्द्रभोगशयनात् नयनाभिरामान् लीलानिमीलिततृषस्तनकादियोगिौ यासेविदान् कमलभूर्भवतो ददर्श नारायणाकृतिमसङ्ख्यतमं निरीक्ष्य सर्वत्र सेवकमपि स्वमवेक्ष्य धाता मायानिमग्नहृदयो विमुमोहयावत् एको बभूविद तदा कबलार्तपाणिः नश्यन्मदे तदनु विश्वपदिं मुहुत्स्वां नत्वा च नूतवतिधा तरितामयाति भूतैः समं प्रमुदितैः प्रविशन्निकेतं वातालयातिप विभो परिपाहि रोगात् इति श्रीमन्नारायणीये ब्रह्मकृतवत्सापहारवर्णनं नाम द्विपञ्चाशत्तमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ त्रिपञ्चाशत्तमं दशकं धेनुकासुरवधवर्णनम् अतीत्य बाल्यं जगतां पदे त्वम् उपेत्य पौगण्डवयो मनोज्ञम् उपेक्ष्य वत्सावनमुत्सवेन प्रावर्तता गोगणपालनायाम् उपक्रमस्यानुगुणैव सेयं मरुत्पुरादिशतपप्रवृत्तिः गोत्रापरित्राणकृतेऽवतीर्णः तदेव देवारपदास्तदा यत् तथापि रामेण समौ वनान्ते वनश्रयौ वीक्ष्य चरन् सुखेन श्रीधाम नाम्नः स्वसहस्य वाचा मोदादगादेनुकाननं त्वम् उत्तालताली निभगेत्वदुत्या बलेन धूतेथ फलेन दोर्भ्यां मृदुकरश्चाप्य पतत्पुरस्तात् फलोत्करो धेनुगतानवोऽपि समुद्यतो दैनिकपालनेऽहं कथौ वदन् दैनिकमत्य पूर्वे इतीव मत्वा ध्रुवमग्रजेन सुरौगयोद्धारमजीगनस्त्वम् तदीयभृत्या नभिजम्बुकत्वे नोपागता नक्रजसंयुतस्त्वम् जम्बूफलानीव तदा निरास्तः कालेषु खेलन् भगवन्निरास्तः विनिक्तदित्वय्यतजम्बुगौगं सनामकत्वात् वरुणस्तदानीं तयाकुलो जम्बुगनामधेयं श्रुतिप्रसिद्धौ यदितेति मन्ये तवावतारस्य फलं मुरारे सञ्जातमत्येति सुरैनुतस्त्वं सत्यं फलं जातमिकेतिहासी बालै समं तालफलान्ययुक्ताः मधुत्रवसृन्ति प्रदन्ति तानि फलानि मेदो परबृन्ति भुक्त्वा तृप्तैश्च तृप्तैर्भवनं फलौगं वहत्प्रकाः वहत्पिरागाः खलु पालकैस्त्वम् हतो हतो धेनुग इत्युपेत्य फलान्यदत्भिर्मधुराणि लोकैः
जयेति जीवेति नुतो विभो त्वं मरुत्पुराधीश्वर पाहि रोगात् इति श्रीमन्नारायणीये रेणुकासुरवधवर्णनं नाम 53तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुःपञ्चाशत्तमं दशकम्। काल्यस्य यमुना हृदे निवासस्य कारणवर्णनम्। त्वत्सेवोत्कक्षौभरीर्नाम पूर्वम् कालिन्द्यन्तर्द्वादशाब्दं तपस्यन् मीनौ राधे स्नेहवान् भोगलोले दाक्ष्यं साक्षात् तैक्षताग्रे कदाचित् त्वत्त्वागन्तं चक्षुतन् वृक्षसूनुं मीनं कञ्चित् चक्षुतल्लक्षयन् सः तप्तश्चित्ते शब्दवानत्र चेत्त्वं गन्धून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालियः क्ष्वेलदर्भात् सर्पाराधे कल्पितं भागमश्नन् तेन क्रोधात् त्वत्पदाम्भोजभाजा पक्षक्षिप्तस्तद्राभं पयोगात् घोरे तस्मिन् सूरजा नीरवासे तीरे वृक्षाक् विक्षिता क्वेलवेगात् पक्षूराधा पेतुरप्रे पतन्तः कारुण्यार्द्रन् त्वन्मनस्तेन जातम् काले तस्मिन्नेकदा सूरपाणिं मुक्त्वा याते यामुनं काननान्तम् तय्युद्धामग्रीष्म भीष्मोष्म तप्ताः गोपाला व्यापिपन् श्वेलतोऽयम् नश्यन् जीवान् विच्युताङ्क्ष्मातलेतान् विश्वान् पश्यन् नच्युतत्वन्दयार्द्रः प्राप्योपान्तं जीवयामासि तत्र पीयूषाम्भो वर्षिभिः श्रीकटाक्षैः किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्विद्युत्थिता गोपसङ्गाः दृष्ट्वाग्रे त्वान् त्वत्कृतं तत्विदन्तः त्वामालिङ्गन् दृष्टनानाप्रभावाः कावश्चैवल्लप्तजीवाः क्षणेन स्फीतानन्दास्त्वाञ्च दृष्ट्वा पुरस्तात् रागाववृः सर्वतो हर्षबाष्पम् व्यामुञ्चन्त्यो मन्दमुद्यन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्च्छा आश्चर्योऽयं क्ष्वेलवेगो मुकुन्देत्युक्तो गोपै नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुक्ताभाङ्गैरक्तरोगां स्तनोषि तादृग्भूतस्फीतकारुण्यभूमा रोगात्पाया वायुकेहादिवास केहादिनाथ इति श्रीमन्नारायणीये कालियस्य यमुना हृदे निवासस्य कारणवर्णनं नाम चतुष्पञ्चाशत्तमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चपञ्चाशत्तमं दशकं कालियनर्धनवर्णनम् अथवारिणि घोरतरं फणिनं प्रतिवारयिदं कृदधीर्भगवन् धृतमारितधीरकनीपतरुं विषमारुदशोषितपर्णचयम् अधिरुह्य पदाम्बुरुहे हेण छतं नवपल्लवतुल्यमनोज्ञरुचा कृतवारिणि दूरतरण्यपतः हरिघूर्णिदघोरतरङ्गगणे भुवनत्रयभारपृथो भवतः गुरुभारविकम्बि विजृम्बिजला हरिमच्चयति स्म तनुःशतकम् तडिनी झटिति स्फुटकोशवती अततिक्षु विचिक्षु परिक्षु पितः
प्रमिथोदरवारिनिनादपरैः उदकादुदगातुरकाधिपतिः त्वदुपान्तमशान्तरुषान्तमनाः पणशृङ्गसहस्रविनिश्रुमरज्वलधग्निगणोप्रविशाम्बुधरम् पुरतः समलोकयताः पशुशृङ्गिनमञ्जनशैलमिव ज्वलदक्षिपरिक्षरदुग्रविशस्वसनोष्मपरः स महाभुजगः परितश्य भवन्तमनन्दबलं समवेष्टयतः स्फुटचेष्टमहो अविलोक्य भवन्तमथाकुलिते तडगामिनिमालहदेनुगणे व्रजगे व्रजगेहतलेभ्य निमित्तशतं समुदीक्ष्य कदा यमुनां पशुपाः अखिलेषु विभो भवदीयदशाम् अवलोक्य जिगाशुषु जीवभरम् फणिबन्धनमाशु विमुच्य च वात् उदकं यदहास जुषा भवताम् अधिरुह्य ततः फणिराजफणान्ननुते भवदा मृदुपादरुचा कलशिञ्जितनूपुरमञ्जुमिलत्करकङ्कणसङ्कुलसङ्वणितम् जगृषु पशुपास्तु दुषुर्मुनयः ववृषुः कुसुमानि सुरेन्द्रगणाः त्वयि नृत्यदिमारुदकेहपते परिपाहि समान् त्वमदान्धगदात् इति श्रीमन्नारायणीये कालियनर्तनवर्णनन् नाम पञ्चपञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ षट्पञ्चाशत्तमं दशकम् आल्यमर्दने भगवदनुग्रहवर्णनम् रुचिरकम्बितकुण्डलमण्डलः सुचिरमीशननर्थितपन्नगे अमरताडिततुन्दिपि सुन्दरं वियति कायति दैवतयौवदे नमति यत्यदमुष्यशिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमतन् पदपङ्करुहाचिरं व्यहरथाकरतालमनोहरम् स्वतव भग्नविभुग्नपणागणे दलिदशोणिदशोणिदपातसी फणिपदावसीतति सन्नताः तदपलास्तव माधव पादयोः अयि पुरैव चिराय परिश्रुत त्वदनुपावविलीनहृतो हिताः मुनिभिरप्यवनाप्यपतैस्तवैः नुनुवुरीश भवन्तमयन्त्रितम् फणिपदूगणभक्तिविलोकन प्रविकसन् करुणाकुलचेतसा फणिपतिर्भवदाच्युत जीवितः त्वयि समर्पितमूर्तिरवानमत् रमणकौ व्रजवारिति मत्यकम् फणिरिपूर्न करोति विरोधिताम् इति भवद्वचनान्यति मानयन् फणिपतिर्निरगातुरगैः समम् फणिवधूजन तत्तमणिव्रज ज्वलितहारतुकूलविभूषितः तडगतैः प्रमताश्रुविमिश्रितैः समकथा स्वजनैर्दिव दिवसावधौ दिशि पुनस्तमसा व्रजमन्दिरं व्रजितुमक्षम एव जनोत्तरे स्वपदि तत्र भवच्चरणाश्रये तव कृशानुरुरुन्द समन्ततः प्रभुतितानत पालय पालयेत् युदयतार्तरवान् पशुपालकान् अभितुमाशुपपादमहानलं किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता हरिलसत्यनु यधुना क्रिययाप्यसौ इति नुत पशुपैर्मुदितैर्विभो हर हरे तुरितैः सह मे गतान् इति श्रीमन्नारायणीये कालियमर्दने भगवदनुग्रह वर्णनन् नाम षट्पञ्चाशत्तमं दशकं समाप्तम्।
नारायणाखिल गुरु भगवन् नमस्ते नारायणाखिल गुरु भगवन् नमस्ते अथ सप्तपञ्चाशत्तमं दशकं प्रलम्बासुरवधवर्णनम् रामसहत्वाभिदिने कामद भगवन् कदो भवान् विपिनम् सूनुभिरपि कोपानां धेनुभिरपि संव्रतो लसत्वेषः सन्दर्शयन् बलाय स्वैरौ वृन्दावनश्रियौ विमलां काण्डीरैः सगपालैः काण्डीरकमागमो वडं क्रीडन् तावत्तावकनितनस्पृहयालुर्गोपमूर्तिरदयालुः दैत्यप्रलम्नामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यभिजानन्निव तेन समन्निबद्धः सौहार्दः वटनिकटे पटुपशुभौ व्यापक्तन् द्वन्द्वयुद्धमारब्धाः गोपान् विपच्य तन्वन् सङ्घं फलपत्रकं भवत्कमपि त्वत्फलभीरुं दैत्यं त्वत्फलकदमन्वमन्यथा बहवन् कल्पितवि कल्पितविजेतृवहने समरे परयूतकं स्वदयितरं श्रीधामानमदत्ताः पराजितो भक्तता सदां प्रथयन् एवं बहुषु विभूमन् बालेषु भगत्सु वाक्यमानेषु रामविजितप्रलम्बः जहार तन्दूरतो भवद्भीत्या तद्दूरं गमयन्तं दृष्ट्वा हरिनिविहितकरिमभरे दैत्यस्वरूपमागात् यत्रूपात् सहिपलो अलोपि चकितो भूत् उच्चतया दैत्यतन्तनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या वृषतुष्टं सपदि पिष्टवानेनम् हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलतोर्युवयोः शिरसि कृता पुष्पवृष्टिरमणगणैः आलम्भो भुवनानां प्रालम्बन्निधनमेव मारचयन् कालौ विहाय सत्यः लोलम्बरुचे हरे हरे क्लेशान् इति श्रीमन्नारायणीये प्रलम्बासुरवधवर्णनन् नाम सप्तपञ्चाशतमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ अष्टपञ्चाशत्तमं दशकं गोगोपाणां दावाग्निमोक्षवर्णनम् त्वयि विहरणलोले कालजालै प्रलम्ब प्रमदनसविलम्बे तेन वस्वैरचाराः तृणकुदुगनिविष्टा दूरदूरं चरन्त्यः किमपि इबपि विबनमैक्षी वाक्यमेषां बभूवुः अनधिकदलिताः क्रौर्यवृन्दावनान्तात् बहिरिदमुपयाधात् काननन्तेनवस्थाः तव विरगविषण्णा ऊष्मलग्रीष्मता मथाप प्रसर विसरदम्बस् व्याकुलास्तम्भमापुः तदनु सगसहायै दूरमन्वीक्ष्य सौरे कलिदसरणिमुञ्जा रण्यसञ्जातखेदम् पशुकुलमपि वीक्ष्य क्षिप्रमाणेतुमारात् त्वयि कदवदिः सर्वतोऽग्निर्जृम्भे सकलहरिदीप्ते घोरभाङ्कार भीमे शिखिनि विशदमार्गा अर्थतत्ता इवार्ताः अहग भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां पापहर्तारमेकम् अलमलिमतिभीत्या सर्वतो मीलयध्वं कृशमिति तव वाचा मीलिताक्षेषु तेषु अनु तव सगनोऽसौ पुत्रमुञ्झाटवीसा सपति ववृतिरेते
अन्धभाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुदि नुदिभिरदिदहासो भक्तनानाविलासः पुनरपि विपिनान्ते प्राचरः पाडलादि प्रसवनिकरमात्र ग्राह्यकर्मानुभावे त्वयि विमुखविमोचै तापपारौ वहन्तं तव भजन वदन्तं भङ्गमुच्चोषयन्तं तव भुजवतु तञ्जत् पूरितेजप्रवाहं तव समयमनेषि यामुनेषु स्थलेषु तदनु जलदजालै भाभिः विगसदमलविद्युत् पीतवासो विलासैः सकल भुवन भाजां हर्षदौ वर्षवेलां क्षिदिधर गुगरेषु स्वैरवासी जनैषीः कुहर तलनिविष्टन् वाङ्गरिष्ठं गिरीन्द्रः सिकिकुलनवकेका वाक्पि स्तोत्रकारी स्फुटत्वच कदम्बस्तोमपुष्पाञ्जलिं च प्रविदधदनुभेजे देवगोवर्तनोऽसौ अथ शरदमुपेतां ताम्बवद्भक्तचेतः विमलसलिलभूरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः भवनपुरपदे त्वं देहि मे तेगसौख्यम् इति श्रीमन्नारायणीये भूगोपानान्दावाक्नि मोक्षवर्णनन् नाम अष्टपञ्चाशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ एकोनषष्टितमं दशकं वेणुगानवर्णनम् त्वत्त्वभूर्णवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुतात्मकं वीक्ष्य मुमुहुरन्वहन् श्रियः अन्मतोन्मदितमानसाक्रमात् त्वद्विलोकनरसात् ततस्ततः गोपिकास्तवन सेहिरे हरे काननोपगतिमप्यकर्मुखे निर्गते भवति तत्तदृष्टयः त्वत्कतेन मनसा मृगेक्षणाः वेणुनादमुपकर्ण्य दूरतः त्वद्विलासकथयाभिरेमिरे आननान्दमितवान् भवानपि स्निग्धपादपतले मनोरमे यत्यया कलितपादमास्थितः प्रत्यपूरयत वेणुनालिकाम् मारबाणतुतकेच्छरीकुलं निर्विकार पशुपक्षिमण्डलम् रावणं चतुर्शतामभिप्रभो तावकं यजनि वेणुकूचितम् वेणुरन्ध्रतराङ्गुलीतलं तालसञ्चलितपादपल्लवम् तस्थितं तव परोक्षमप्यहो सौविचिन्त्य मुमुहुर्व्रजाङ्गनाः निर्विषङ्गपवतङ्गदर्शिनीः केचरी कथमृगान् पशूनपि त्वत्पदप्रणयिकाननञ्चता धन्यधन्यमिति नन्वमानयन् आपिपेयमदराङ्कृतं तथा वेणुभुक्तरसशेषमेकता दूरदोपदकृतं दुराशयेत् व्याकुला मुहुरिमासमामुहन् प्रत्यगञ्च पुनरिक्तमङ्कनाः चित्तयो निजनिधातनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुर्विह कृत्यमूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्नतस्यान्यवास्यात् तासां त्वेगं तत्त्वयल्लब्धमासीत् भाग्यं पाहि मां मारुतेश इति श्रीमन्नारायणीये वेणुगानवर्णनं नाम
एकोनषष्टितमं दशकं समाप्तं। नारायणाखिलगुरु भगवन्नमस्ते। नारायणाखिलगुरु भगवन्नमस्ते। अथ षष्टितमं दशकं गोपी वस्त्रापहरणवर्णनम्। मदनातुरचेतसोऽन्वहं भवतं कृत्वा यतास्य काम्यया यमुनातटसीं निसैकतीं तरलाक्षो गिरिजां समार्चिचन् तव नाम कथारता समं सुदुःशप्रातरुभागता नदी उपहारशतैरपूजयन् कयितो नन्दसु सुधो भवेदिति इति मासमुमाहितौ व्रताः रपि वीक्ष्यथा भवान् करुणामृदुलोन्नतीतटम् समयासि तदनुग्रहेच्छया नियमावसितौ निजाम्बरम् तटसी मन्यवमुच्यतास्तदा यमुना जलखेलनाकुलाः पुरतस्त्वामवलोक्य लज्जिताः कृपया नमिता ननास्वतः वनिता स्वम्बरजालमन्तिके निहितं परिगृह्य भूरुतः विढबन् त्वन्दरसादिरूढवान् इह तावदुपेत्य नीयताम् वसनं वः सुदृशो यथम् इति नर्म मृदुस्मिते त्वयि युवतिव्यामुमुहे वधूजनेः अयि जीव किरं किशोरनः धवतासीरवशीकरोक्षि किम् प्रदिशाम्बरमम्बुजेक्षणे द्युतितस्त्वं स्मितमेव दत्तवान् अधिरुह्य तटं कृताञ्जलिः परिशुद्धा स्वगतिर्निरीक्षताः वसनान्यखिलान्यनुग्रहम् पुनरेवङ्गिरमभ्यदामुदा विदितन्ननुवो मनीक्षितम् पतितारस्विकयोग्यमुत्तरम् यमुनापुरिने स चन्द्रिकाः क्षणदा इत्यपलास्तमुज्जिवान् उपकर्ण्य भवन्मुखच्युतम् मधुनिष्यन्ति वचो बृहीतृषः प्रणयादयि वीक्ष्यते वदनाब्जं शनकैर्गृहं गताः इति नन्वनुगृह्य वल्लवीः विपिनान्तेषु पुरेव सञ्चरन् करुणाशिशिरो हरे हर सरयामे सकला मया बलिम् इति श्रीमन्नारायणीये कूपी वस्त्रापहरणवर्णनं नाम षष्टितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकषष्टितमं दशकं यज्ञपत्न्युद्धरणवर्णनम्। ततश्च बृन्दावनतोदिदूरतः वनङ्कतस्वं खलु गोपगोकुलैः कृतन्दरे भक्ततरत्विजाङ्गनाः कदम्बकानुग्रहणाग्रहौ वहन् तदो निरीक्ष्य शरणे वनान्तरे किशोरलोकं किशोरलोकं सुषिधिं तृषाकुलम् अदूरदो यज्ञपरान् द्विजान् प्रति व्यसर्जयोधीति वियाचनायतान् कतेष्वदो तेष्वपिधाय ते भितां कुमारकेष्वोदनया शिश प्रभो श्रुतिस्थिरा अप्यपि निन्युरस्त्रुतिं न किञ्चित् सुश्च महीसुरोत्तमाग अनादरात् खिन्नदियो हि बालकाग समाययोर्युक्तमिदं हि यज्वसु चिरादभक्ता खलु ते महीसुराः कथं हि भक्तन् त्वयि तैः समर्प्यते निवेदयत्वं गृहिणी जनाय मां दिशेयुरन्नं करुणाकुलायिमाग इति स्मितार्द्रं भवतेदिता गताग ते दारकातार जनय्ययाचिरे
गृहीतनाम्नि त्वयि सम्भ्रमाकुलाः चतुर्विधं भोज्यरसं प्रगृह्यताः चिरनृतौ त्वत्प्रविलोकनाग्रहाः स्वकैर्निरुद्धा अपि तु तूर्णमाययुः विलोलपिञ्चञ्चिकुरे कपोलयोः समुल्लसत्कुण्डलमार्द्रमीक्षिते निधाय बाहुं सुहृतं संसीमनि चितं भवन्तं समलोकयन्तताः तथा च काचित् त्वदुपागमुच्यथा गृहीतहस्ता कयितेन यज्वना तदैव सञ्चिन्त्य भवन्तमञ्जसा विवेश कैवल्यमहोकृतिं यसौ आदाय भोज्याननुगृह्यथा पुनः त्वदङ्गसङ्गं स्मृतयोजतीर्गृहं विलोक्य यज्ञाय विसर्जयन्निमाः जगर्थभर्तॄन् पिता स्वगर्गणान् निरूप्य दोषान् निरूप्य दोषान् निजमङ्गनाजने विलोक्य भक्तिं च पुनर्विचारिभिः प्रबुद्ध तत्त्वैः त्वमभिष्टुतो ध्वजैः मरुत्पुराधीश निरुन्धि मेघतान् इति श्रीमन्नारायणीये यज्ञपत्नीधरणवर्णनं नाम एकषष्टितमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ त्रिषष्टितमं दशकम् इन्द्रयागविघातवर्णनम् कदाचित् गोपालान् विहितमगसंभारविभवान् निरीक्ष्य त्वं सौरे मघवमदमुत्वं सिधुमनाः विजानन्नप्येतान् विनयमृदनन्दादिपशुपान् अपृच्छ्य को वायं जनक भवता मुच्यमयिति बभाषे नन्दस्वां सुतनन् विधेयो मघवतः मखो मखो वर्षे वर्षे सुखयति स वर्षेण पृथिवी नृणां वर्षायतन्निखिल उपजीव्यं महितले विशेषा तस्माकं तृणसलिल जीवा हि बसवः इति श्रुत्वा वाचं पितुरै भवानागसरसं तिहेत् तन्नो सत्यं महवचनिता वृष्टिरिति यत् अधिष्ठं जीवानां सृजति खलु वृष्टिं समुचितां महारण्ये वृक्षाः किमिव बलिमिन्द्राय तदते इदं तावत् सत्यै यदिह पशवो न कुलधनं तदा जीव्यायासौ बलिरचलभर्त्रे समुचितः सुरेभ्योऽप्युत्कृष्टा ननु धरणि देवा कक्षिदितले ततस्ते प्यारात्या इति जगदिदध्वन् निजजनात् भवत्वाचं श्रुत्वा बहुमतियुतास्तेऽपि पशुपाः विजेन्द्रो नर्च्छन्तो बलिमददुरुच्छैषिति यदुः प्रातक्षिण्यं सुपृशमद मनमन्नाधरयुताग त्वमादः शैलात्मा बलिमहिलमाभीर पुरतः अवोक्च अवोक्चस्व चैवं तान् किमिह विदतं मे निगदितं गिरीन्द्रो न त्वेष स्वपरिमुपभुङ्क्ते स्वबहुशा अयं गोत्रो गोत्र विशिच कुपिते रक्षितुमलं समस्ता नित्युक्ता जगृषुदखिला कोकुलजुषु जुषः परिप्रीता याथाः खलु भवदु पेता व्रजजुषः व्रजै यावत्तावन् निजमग विभङ्गन् निशमयन् भवन्तं जानन्नप्यति करसजा क्रान्तहृदयः न सेहे देवेन्द्रस्त्वदुपरचितान्मोन्नतिरपि मनुष्यत्वयि यातो मधुपिदपि देवेश विनयं विदत्ते चेन्नष्टस्त्रिदश सदसाङ्गोऽपि महिमा ततश्च त्वं शिष्ये पशुभहदकस्य श्रियमिति प्रवृत्तस्त्वां जेतुं स किल मघवा दुर्मदनिधिः
त्वदा वासं हन्तुं प्रलयजलतानम्भरभुवि प्रहिण्वन् बिभ्राणः कुलिशमयमभ्रे बहमनः प्रतस् प्रतस्थेन्यैरन्तर्दहनमरुतात्यैर्विकसितः भवन् माया नैव त्रिभुवनपदे मोहयति तम् कृतश्चेत् विजकरुणया शैलकृपया कृपया यनादङ्कोऽस्माकन्नियत इति विश्वास्य पशुपान् अहो खिन्नायाथो गिरिपितति सञ्चिन्त्य निवसन् मरुत्केहातीश प्रणतमुरवैरिन् मम गतान् इति श्रीमन्नारायणीये इन्द्रयागविभागवर्णनन् नाम द्विषष्टितमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ त्रिषष्टितमं दशकम् ओवर्तनोद्धरणवर्णनम् तदुशिरे किल दक्षिणमक्षतच्छिनदजृम्बिदकम्बिदतिक्तटाग सुषमया भवतङ्गतुलाङ्कताः प्रजपतो परिवारितरास्त्वया विपुलकरगमिश्रैस्तोयधारानिपातैः तिशि तिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमतिदशृण्वन् मा पिपीधेत्यपाणिः कुलैग खलु गोत्रो दैवतं शत्रोः विहदि विहसरुद्रा रुद्यात् ऊनुवः संशयोऽस्मिन् इति सकसितवादी देवगोवर्तनात्रिं त्वरितमुदमुमूलो मूलतो बालदोर्प्याम् तदनु गिरिवरस्य प्रोत्तृतस्यास्य तावत् सिगतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान् तेन कोपानतस्तात् उपनिदतदत्ता हस्तपद्मेन शैलम् भवति विद्रुतशैले लिखाभिर्वयसैः अभिविहितविलासं केलिलापातिलोले सविदमिलितधेनोरेगहस्तेन कण्ठूयजि सदि पशुपालास्तोषमैषन्त सर्वे अधिमहान् गिरिदेशतु वामके करसरोरुहितन्धरते चिरं किमिदमद्भुतमत्रिफलन् फलन्विधि त्वदवलोकिपिरागतिकोपकैः अगतास्यममुष्य पठोत्तिरिं व्यथितबाहुरसावरोपयेत् इति हरिस्त्वयि भक्तविहर्षणः दिवस सप्तकमुक्रमवर्षयत् अचलति त्वयि देव पदात्पदं कलिद सर्वजले च गणोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितति समुपात्रवत् शमबुपेयुषि वर्षपदे तदा पशुपतेन कुले च विनिर्गते भुवि विभो समुपाहितभूतरः प्रमुदितैः पशुपैः परिरेपिषे धरणिमेव पुरा कृतवानसि शिबिधरोद्धरणे तव कश्रमः इति शैलः कमलापते कुरुपुरालय पालय माङ्गतात् इति श्रीमन्नारायणीये गोवर्तनोद्धरणवर्णनन् नाम त्रिषष्टितमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ चतुष्षष्टितमं दशकं गोविन्दपट्टाभिषेकवर्णनम् आलोक्य शैलोधरणातिरूपं प्रभावमुच्चैस्तव गोपलोकः
विश्वेश्वरन् त्वामभिमत्य विश्वे नन्दं भवज्जातगमन्वपृच्छन् वर्गोदितो निर्गदितो निजाय वर्गाय तातेन तव प्रभावः पूर्वादिकस्त्वय्यनुराग येषाम् ऐतिष्ठ तावत् बहुमानभारः तदोवमानोदित तत्त्वबोधः सुरादिराजः सत दिव्यगव्या उपेच तुष्टावसनष्टगर्वः दृष्ट्वा पदाब्जम् मणिमौलिना ते स्नेहस्नुतैस्त्वां सुरभिपयोभिः गोविन्दनामाङ्गितमप्यषिञ्चत् ऐरावतोपाकृतदिव्यगङ्गा पादोऽपि रिन्द्रोऽपि छजादहर्षः जगत्त्रयेशे त्वयि गोकुलेशे तथाभिषिक्ते सदि गोपवाटः नाकेऽपि वैकुण्ठपदेऽप्यलभ्यां श्रियं प्रपेते भवतः प्रभावात् कदाचिदन्तर्यमुनं प्रभाते स्नायन् पिता वारुणपूरुषेण नीतस्तमानेतु महापुरीं त्वं तावारुणीङ्कारणमत्यरूपः ससभ्रमन्तेन जलातिपेन प्रपूतितस्वं प्रतिगृह्यतातम् उपागतस्तत्क्षणमात्मगेहं पिता वदत्तच्चरितं निजेभ्यः हरिर्विनिश्चित्य भवन्तमेतात् भवत्पदालोकन भक्ततृष्णात् निरीक्ष विष्णो परमं पदं तत् तुराबमन्यै त्वमदीदृतुषस्ता तुराबमन्यै त्वमदीदृशस्तान् स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरन्निमग्नाः खलु गोपसङ्गाः त्वयैव भूमन् पुनरुद्धृतास्ते करपदरवदेवन् देवपुत्रावतारे निजपदमनवाप्यं दर्शितं भक्तिभाजां तदिह पशुपरूपी त्वं हि साक्षात् परात्मा पवनपुरनिवासिन् पाहि मामेभ्यः इति श्रीमन्नारायणीये गोविन्दपट्टाभिषेकवर्णनं नाम चतुष्षष्टितमं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ पञ्चषष्टितमं दशकं गोपी समागमानवर्णनम् गोपीजनाय गचितं निजमावसाने मारोत्सवं त्वमदसादयितुं प्रवृत्तः सान्द्रेण सान्द्रमगसा शिशिरीकृताशे प्रापुपूरयो मुरलिका यमुनावनान्ते सम्मोचनाभिरुधिरस्वरमण्डलाभिः सम्मोचयन्तमखिलं भुवनान्तरालं त्वत्वेणुनादमुपकर्ण्य विभोतरुण्यः तत्तातृशङ्कमपि चित्तविमोहमापुः तागेककृत्य निरतास्तनय प्रसक्ताः कान्तोपसेवनपराश सरोरुहाक्ष्यः सर्वविदृज्य मुरलीरवमोहितास्ते कान्तारते शमयि कान्ततनो समेताः काश्चिन्निजाङ्गपरिभूषणमादतानाः वेणुप्रणादमुपकर्ण्य कृतार्थभूषाः त्वामागताननु तथैव विभूषिताभ्यः तायेव सम्ररुचिरे तव लोचनाय आरन्निदम्बभुवि काचन धारयन्ति काञ्चीं च कण्ठभुवितेव समागता त्वाम् आदित्वमात्मजगनस्य मुकुन्दधुप्यं तुभ्यं यक्तं बभाष इव मुक्तमुखी विशेषात् काचित् कुचे पुनरसञ्जित कञ्चुलीका व्यामोहत परमधूपि रलक्ष्यमाणा स्वामाययौ निरुपम प्रणयाधिभार राज्याभिषेकविधये कलशीतरेव काश्चित् गृहात् किल निरेतुमपारयन्त्यः
त्वामेव देव हृदये सुदृढौ विभाव्य देहं विधूय परचित् सुखरूपमेकं त्वामाविशन् परमिमान् अनुधन्य धन्याः चारात्मना न परमात्मतया स्मरन्त्यः नार्यो गता परमहंस गतिं क्षणेन तन्त्वां प्रकाश परमात्मतनुं कथञ्चित् चित्ते भगन्नमृतमश्रममश्नुवीय अभ्यागतापिरपितो व्रजसुन्दरीभिः मुक्तस्मिदात्र वदन करुणावलोकी निःसीमकान्तिजलधिस्त्वमवेक्ष्यमाणः विश्वैककृत्य हर मे भवनेश रोगान् इति श्रीमन्नारायणीये गोपी समागमानवर्णनन् नाम पञ्चाषष्टितमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ षट्षष्टितमं दशकं गोपीजनालातनवर्णनन् उपयाथानां सुतृषां कुसुमायुधपाणपादविवशानाम् अभिवाञ्छितौ विधातुं कृतमतिरभिथा जगादवाममिव गगनगतं मुनिनिवहं श्रावयितुं जगितकुलवधू धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम् आकर्ण्यते प्रतीपां वाणी मे नित्युषपरं निधीनाः मामा करुणा सिन्धो परित्यजेत्यति चिरौ विलेपुस्थाः तासां रुतिरैलपितैः करुणाकुलमानसो मुरारे त्वं कापि समं प्रवृत्तः यमुनापुलिनेषु काममभिरन्तुम् चन्द्रकरस्यन्दलसत् सुन्दर यमुना तटान्तवीथीषु कोऽपि जनोत्तरीयैः आपादितो संस्थरो यशीतस्त्वं सुमधुर नर्मालपनैः करसङ्ग्रहणैश्च चुम्बलोल्लासैः ताढालिङ्गनसङ्गैः त्वमङ्गनालोकमाकुली च कृषे वासोहरनदिये वासोहरनदीनेयत् वासोहरणं प्रतिश्रुतं तासां तदपि विभोरसविवशत् स्वान्तानां कान्तसुब्रुवा मतथाः कन्दलितघर्मलेशं कुन्तमृदुस्वेरवक्रपादो धातोजं नन्दस्तुतत्वान् त्रिजगत् सुन्दरमुपभूक्य नन्दिता बालाः विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधा पुङ्गपयोदर साधुपरीरम्बलोलुपात्मानम् आराधये भवन्तं भवनपुराधीश समय सकलकदान् इति श्रीमन्नारायणीये गोपीजनाह्लादनवर्णनन् नाम षट्षष्टितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ सप्तषष्टितमं दशकं भगवतस्थिनो दानादिवर्णनम् स्फुरत्परानन्दरसात्मकेन तया समासादितभोगलीलाग असीममानन्दभरं प्रपन्नाः मकान्तमापोर्मदमम्बुजाक्ष्यः निलीयते सो मयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वा कलिताभिमानाः गिरीश गोविन्द तिरोक्षितो भूः राधापि तान् तावद जातगर्वाम् अतिप्रियाङ्गोपवधू मुरारे भवानुपादाय यतो विदूरं तया सगस्वैरविहारकारी तिरोहितो तत्त्वयि जाततापाः समं समेता कमलाक्षताक्ष्यः वने वने त्वां परिमार्गयन्त्यः विषादमापोर्बहवन्न पारम्
आच्छूतः चम्बककर्णिकार आमल्लिके मालतिबालवल्यः किंवीक्षितो नो हृदयैकचोर इत्यादि तास्त्वत् प्रवणाविलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्थी त्वां भावना चक्षुषि वीक्ष्य काचित् तापं सखीनां द्विगुणी सकारा स्वतात्मिकात्था यमुनातडान्ते तवानुचक्रुः किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् तया विमुक्तां ददृशुष्य राधाम् ततः समन्ता विपिने समन्तात् तमोवतारावधिमार्गयन्त्यः पुनर्विमिश्रा यमुनातडान्ते वृषौ विलेपुष्य जगुर्गुणांस्ते तथा व्यथा मानसानां प्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनात्मा त्वं प्रादुरासीरयि सन्दिग्धसन्दर्शनमात्मकान्तं पावीक्ष्य तन्व्यस् सगसा तदानीं किं प्रमदादिपारात् सत्वं गतात्पालय मारुतेश इति श्रीमन्नारायणीये भगवतस्थिनोधानादिवर्णनं नाम सप्तषष्टितमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ अष्टषष्टितमं दशकं गोपीनां भगवत्समागमादिवर्णनम् तव विलोकनात् कृष्णा गोपिका जनाः प्रमदसङ्कुलाः कृष्णा पङ्कजे क्षण अमृतधारया कृष्णा संवृता इव स्मितिततान्ततो कृष्णा त्वत्पुरो कथाः तदनु काचन कृष्णा त्वत्कराम्बुजं सपति गृह्णति कृष्णा निर्विशङ्कितम् घनभयोतरे कृष्णा सन्निधाय सा उलगसंवृता कृष्णा तत्तुषीचिरम् तव विभो परा कृष्णा कोमलम्बुजं निजकलान्तरे कृष्णा पर्यवेष्टय जलसमुत्कटं कृष्णा प्राणमारुतं प्रतिनिरन्तति कृष्णा अधिह प्रतिनिरन्ततीव कृष्णा अधिहर्षुला अभगतत् अधगतत्र बा कृष्णा कापि कामिनी तव मुगाम्बुजात् कृष्णा पूकचर्वितम् प्रतिगृह्यत कृष्णा वक्त्रपङ्कजे निदधति कथा कृष्णा पूर्णकामताम् विकरुणो वने कृष्णा संविहाय माम् अभगतोऽसि खा कृष्णा त्वामिक स्पृशेत् इति सरोषया कृष्णा तावदेकया सजललोचनं कृष्णा वीक्षितो भवान् इति मुदा कुलै कृष्णा वल्लवी जनैः समुमपाहतो कृष्णा यामुने तटे मृदुकुचाम्बरै कृष्णा कल्पितासने कुसृणपासुरे कृष्णा पर्यसोपताः कतिपिता कृपा कृष्णा गोपि सर्वतः त्रिदयोदया कृष्णा केचिताश्रिते कदिचिति तृषा कृष्णा मातुसेष्वपि यभिहितो भवान् कृष्णा वल्लवी जनैः अयि कुमारिका राधे नैव शङ्क्यताम् कठिनता मयि रथे प्रेम कातरे मयि तु चेतसो राधे वे वो निवृत्तये हृदमिदं मयेऽत्र रथे युचिवान् भवान् अयि निशम्यतां राधे जीववल्लभाः प्रियतमो जनो राधे नेतृषो मम तदिह रम्यतां राधे रम्ययामिनीश्वर परोत मिथि राधे आलभो विभो
इति किराकितं कृष्णामोदमेदुरैः व्रजवधूजनैः कृष्णासाकमारमन् कौतुक कृष्णारासकेलने पुरुपुरीपते कृष्णा पाहि मां गतात् इति श्रीमन्नारायणीये गोपीनां भगवतो समागमादिवर्णनं नाम अष्टषष्टितमं दशकं समाप्तम्। नारायणाखिल गुरु भगवन्नमस्ते। नारायणाखिल गुरु भगवन्नमस्ते। अथ एकोनसप्ततितमं दशकं रासक्रीडावर्णनम् केशपाशकृतपिञ्जिका विदति सञ्जलन्मकरकुण्डलम् आरजालवनमालिकाललितमङ्गरागगनसौरभम् पीतचेलकृतकाञ्चिकाञ्चितमुदञ्जतं सुमणिनूपुरम् रासकेलिपरिपूषितन्तव हि रूपमीश कलयामहे तावदेव कृतमण्डने कलितकञ्चुलीककुचमण्डले गण्डलोलमणिकुण्डले युवतिमण्डले दपरिमण्डले अन्दरा सकल सुन्दरी युगलमिन्दिरा रमण सञ्चरन् मञ्जुलान्तदनुरासकेलिमयि कञ्जनापसमुपाददा पाददाः वासुदेव तव पासमानमिग रासकेलिरस सौरभम् दूरथोऽपि खलु नारदा कदिदमाकलय्य कुतुकाकुला वेशभूषण विलास पेशल विलासिनी शत समावृता नागतो युगपदा कथा वियदि बेगतो तत्सुरमण्डली वेणुनादकृततानन तानन वेणुनादकृततान तानना तानतानगल कानराग कदि योचना लोपनीय मृदुपादपादकृततालमेलन मनोहरम् पाणिसङ्वनित कङ्गणञ्च मुहुरम् कंसलम्बितकराम्बुजम् श्रोणिबिम्बचलतम्बरं भजदरासकेलिरसडम्बरम् स्पर्धया विरचितानुकानकृत तार तार मधुरस्वरे नर्दनीद ललितांग तांगहार लुलितांगहार मणिभूषणे सम्मदेन कृत पुष्पवर्षमल मुन्मिषति विशताङ्कुलम् चिन्मये त्वयि निलीयमानमिव सम्मुमोह सवधूकुलम् स्विन्न सन्नतनु वल्लरी तदनु कापि नाम पशुपाङ्गना कान्दमं समवलम्बदे स्म तव तान्दिभार मुगुलेक्षणा काचिदा चलित कुन्तला नवपटीरसार घन सौरभम् वञ्जनेय तव सञ्चुचुम्ब भुज मञ्जितोरुपुलकाङ्कुरा कापि कण्ठभुवि सन्निधाय निज कण्ठमाकुलित कुण्डलम् पुण्यपूरनिधिरन्ववाप तव पूगचर्वितरसामृतम् इन्दिरा विकृति मन्दिरं भुवन सुन्दरं हि नडनान्तरे त्वामवाप्य तदुरङ्गना किमुन सम्मतोन्मत शान्तरम् गानमीश विरदङ्क्रमेण किल वाद्यमेलनमुपारतम् ब्रह्मसम्मतरसाकुला सतसि केवलन्ननुर्दरङ्गना नावितन्नपि च नीविकां किमपि कुन्तलीमपि च कञ्चुलीं ज्योतिषामपि कदम्बगन्ति विविलम्बितं किमपरं ब्रुवे मोदसीम्नि भुवनं विलाप्य विकृतिं समाप्य च ततो विभो केलि संवृतित निर्मलाङ्गनवकर्मलेश सुभकात्मनां मन्मथा सगनच्छेदसां पशुपयोषितां सुकृतचोदितः तावदा कलितमूर्तिराधतितमारवीर परमोत्सवान् केलिभेद परिलोलितापि रतिलालितापि रबलालिभिः स्वैरमीश ननु सूरजापयसि चारु नाम विधृतिव्यताः
काननेऽपि च विसारि शीतलकिशोरमारुतमनोहरे सूनसौरभममये विलेसितविलासिनीशतविमोहनम् कामिनीरितिः यामिनीषु खलु कामनीयगनिधे भवान् पूर्णसम्मतरसां रसार्णवङ्कमपि यो हि गम्यम् अनुभावयन् रङ्गसङ्गरमुखानपीह पाङ्गनासु बहुमानयन् भक्तलोककमनीय रूपकमनीय कृष्ण परिपाहि माम् इति श्रीमन्नारायणीये रासक्रीडावर्णनन् नाम एकोनसप्ततितमं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ सप्ततितमं दशकं सुदर्शन शापमोक्षवर्णनम् शङ्खचूडवतवर्णनम् वृषभासुरवधवर्णनम् च इति त्वयिरसाकुलं रमितवल्लभे वल्लवाः कदापि पुरमम्बिका कमितिरम्बिका कानने समेत्य भवता समन्निशिनिषेव्य दिव्योत्सवम् सुखं सुषुपुरक्रसीत् प्रजपमुक्रनागस्तदा समुन्मुखमतोन्मुखैरभिगथेऽपि तस्मिन् बलात् अमुञ्चति भवत्पदे न्यपति पाहि पाहीति तैः तदा खलु पदा भवान् समुपगम्य पस्पर्शतम् बभौ च सन्निजां तनुम् समुपसाद्य वैद्याधरीं सुदर्शनतर प्रभो ननु सुदर्शनाख्योऽस्म्यहम् मुनिन् क्वचित् पाकसन् तहे तैहमां गदुर्वाहसम् भवत्पदसमर्पणा कमलतां ततोऽस्मि च्यसौ सुवन्निजपदव्ययौ प्रजपदञ्च गोपामुता तथापि खलु शीलिना विहरति त्वयि स्त्रीजनैः जहार तनतानुक सखिल शङ्खचूटोपलाः अतिथृतमुनिस्तृतस्तमत मुक्तनारीजनम् रुरोचित शिरोमणिम् फलप्रुते च तस्या तथाः दिनेषु च सुकृज्जनैः सगवनेषु लीलापरम् मनोभव मनोहरम् रसितवेणुनादामृतम् भवन्तममरीतृषाममृतपारणातायिनम् विचिन्त्य किमु नालपन् विरहतापिता गोपिकाः भोजराजपृतकस्त्वतत्कचित् कष्टतुष्टपदतृष्टिरतृष्टः निष्ठुराकृतिरपष्टुनि नरपष्टुनिनाथः तिष्ठते स्वपवते वृषरूपी शाक्परोत जगति त्रिदिहारी मूर्तिमेष प्रगतिं प्रदधानः पङ्क्तिमाशु परिपूर्ण्य पशूनां छन्दसा निधिमवाप भवन्तम् तुङ्गशृङ्गमुखम् अश्वभियन्तं सङ्गृह्य तपसाभियन्तं पत्रं पत्ररूपमयि दैत्यमपत्रम् मर्दयन्नमतयः सुरलोकम् चित्रमत्य भगवन् वृषघातात् सुद्धिराजनि वृषस्तिरुर्व्यां वर्तते च वृषच्छेदसि भूयान् मोदयित्यपि नुतोऽसि सुरैस्त्वम् औक्षकाणि परिधावद दूरं वीक्ष्यतामदमिहोक्ष विभेदी इत्थमातहसितैः सककोपैः केगगस्त्वमवमातपुरेश इति श्रीमन्नारायणीये सुदर्शनशापमोक्षवर्णनं शङ्खचूडावतवर्णनं वृषभासुरवतवर्णनं चेति सप्ततितमं दशकं समाप्तम् नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ एकसप्ततितमं दशकं केशीवतवर्णनं व्योमासुरवतवर्णनं च
यत्नेषु सर्वेषु अभिनावकेशी केशीश भोजेषि दुरिष्टबन्धुः त्वं सिन्धुजावाप्य इतीव मत्वा सम्प्राप्तवान् सिन्धुजवाजिरूपः गन्धर्वधामेश गतोऽपि रुक्षैः नादैः समुद्वेजित सर्वलोकः भवद्विलोकावतिकोपवाटीं प्रमथ्य पाप पुनरापतत्वाम् दाक्षार्पिताङ्के तव ताक्षये एषः चिक्षेप वक्षो भुवि नाम पादम् मृगोपदाघातकथा कथा निशम्य स्वेनापि शक्यन्ततीव मोहात् प्रवञ्चयन्नस्य पुराञ्जलन्द्राग् अमुञ्च चिक्षेपि दूरदूरम् सम्मूर्छितोभिः यदि मूर्छितेन रोदोष्मणाखातिदुमातृतस्त्वाम् तं वागदण्डे कृततिश्च वाहा दण्डन्यतास्तस्य मुखे तदानीं तत्वृत्तिरुद्धश्वसनो गदासुः सप्तीभवन्नप्ययमैक्यमागात् आलम्बमात्रेण पशुसुराणां प्रसादके नूत्न इवाश्ममेधे कृते त्वया हर्षवसात् सुरेन्द्राग त्वां तुष्टुवुः केशव नामधेयम् कंसाय ते शौरि सुतस्त्वमुक्त्वा तन्तत्त्वतोत्वं प्रतिरुध्य वाचा प्राप्तेन केशिक्षपणावसाने श्रीनारतेन त्वमभिष्टुतो भूः तदापि कोपैः सककाननान्ते निलाय न क्रीडन नलोलुबन् त्वां मयात्मज प्राप दुरन्तमायः यो व्योमापितोऽस्यो मचरो भरोतिः सचोरपालायितवल्लवेषु चोरायितो गोप सुषुन्पशुंश्च गुहा गुहासु कृत्वा पितते शिलाभिः त्वया च भूत्वा परिमर्तितोऽभूत् एवं विदैश्चात्पुतकेलिपेदैः आनन्दमूर्च्छा मधुलाम्रजस्य पदे पदे नूतनयन्न सीमां परात्मरूपिन् पवनेशपायाः इति श्रीमन्नारायणीये केशीवतवर्णनं व्योमासुरवतवर्णनं चेति एकसप्तितमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ द्विसप्ततितमं दशकम् अक्रूरस्य गोकुलो यात्रावर्णनम् कंसोदनारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदय सखि कान्तिनेयम् आहूय कार्मुकमकच्छलतो भवन्तम् आनेतुमेन महिनो दहिनादशायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षम् अमनाः क्षितिपालपीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमधिपूरितरं बभार सोऽयं रथेन सुकृती भवतो निवासं कच्छन् मनोरथकणां त्वयि धार्यमाणान् आस्वादयन् मुहुरभावपयेन दैवं सम्प्रार्थयन् पदि न किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतकीदकदिं पुमांसम् रक्ष्यामि किं स्विदपि नाम परिष्वजेयम् किं वक्ष्यते स खलु मां क्वनु वीक्षत स्यात् इत्थन्निनाय स भवन्मयमेव मार्गम् भूयक्रमादपि विशन् भवदङ्घ्रिपूतम् वृन्दावनं हरविरिञ्ज सुराभिवन्द्यम् आनन्दमग्नैव लग्न इव प्रमोहे किङ्किन्दशान्तरमवापन पङ्कजाक्ष पश्यन्नवन्तदभवत् विकृतिस्थलानि पांशुष्ववेष्टदभवच्चरणाङ्कितेषु किं ब्रूमहे बहुजनाहि तदाभिजाताः एवं तु भक्तितरला विरला परात्मन् सायं स भवनानि भवच्चरित्रगीतामृतप्रसृतकर्ण रसायनानि पश्यन् प्रमोदसरिदेव किलोक्यमानः
कच्छन् भवत्पवनसन्निधिमन्वयासीत् तावत् तदर्श पशुतोक विलोकलोलम् भक्तोत्तमागतिमिव प्रतिपालयन्तम् उमन् भवन्तमयमत्वजवन्तमन्तर्ब्रह्मानुभूति रससिन्धुमिभूत्वमन्तम् सायन्तनाप्लव विशेष विविक्त गात्रौ त्वौ पीत नील रुचिराम्बरलोभनीयौ नादि प्रपञ्च कृतभूषण चारुवेशौ मन्दस्मितात्रवदनौ स युवान् ददर्श दूरात् रथात् समवरुक्ष्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विता मिताक्षरगिरा कुशलानुयोगी वाणीं प्रहृत्य सबलोत गृहन्निनेत नन्देन सागममिदादरमर्चयित्वा कैयातवन्ततुदितान् शमय्य वार्ताम् गोपेषु भूपति निदेश कथा निवेद्य नानाकथापिरिगतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनो राधागृहेन भवने किमु मैत्रविन्दे दूतो विलम्बत इति प्रमदापिरिच्छैः आशागिदो निशिमरुत्पुरनाथपायाः इति श्रीमन्नारायणीये अग्रूरस्य गोकुलो यात्रवर्णनं नाम द्विसप्ततितमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ त्रिसप्ततितमं दशकं भगवतो मथुरा प्रस्थानवर्णनम् निशमय्य तावत यानवार्तां वृषमार्ता पशुपालपालिकास्ताः किमिदं कथन्विधीमाः समवेदा परिदेवितान्यकुर्वन् करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजे तनन्यनाथाः पदन किमु दैवमेवमासीत् इति तास्वत् कथमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापपरन्नितम्बिनीनां समयिष्यन् व्यमुच सखायमेकम् अचिराद् पयामि सन्निधौ वः भविदा साधु मयैव सङ्गमश्रीः अमृताम्बुनिधौ निदं निमज्जयिष्ये धृतमित्याश्वसितावधूरकाशीः सविषादपरन् सयाच्चमुच्चैः अधिदूरं वलिताभिरीक्ष्यमाणः मृदुतत्तिशिपातयन्नवाङ्गान् सबलोक्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लवानां मनसा चानुगतोत वल्लभानां वनमार्तमृगौ विषण्ण वृक्षं समतीतो यमुनातटीमयासीः नियमाय निबच्च वारुणि त्वाम् अभिवीक्ष्याथ रथेऽपि कान्तिनेयः विवशो जनिकिन्वितौ विभोस्ते ननु चित्रं तव लोकनं समन्तात् पुनरेष निमञ्च पुण्यशाली पुरुषन् त्वां परमं भुजङ्गभोगे अरिकम्बुकदाम्बुजैः सुरशुद्धौ कपरीतमालिलोके सददा परमात्म सौख्य सिंधौ विनिमग्न प्रणुवन् प्रकार भेदैः अविलोक्य पुनश्च हर्ष सिंधोः अनुवृत्या पुलकावृतो ययौ त्वां किमु शीतलिमामकाञ्जलेयत् पुलकोसा विदिश्चोदितेन तेन अधिहर्ष निरुद्धरेण सार्धम् रथवासी भवनेषु पाहि मां त्वम् इति श्रीमन्नारायणीये भगवतो मथुरा प्रस्थानवर्णनं नाम त्रिसप्ततितमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते सर्वं श्रीकृष्णार्पणमस्तु